वेलकम टू EPG पाठशाला भवद्भ्यः स्वागतं। पंचमं पत्रं प्रचलति। लघुशब्देन्दुशेखरे अच्चसन्धिप्रकरणे षष्ठः पाठः भवति। नवमः पाठः अद्य प्रवर्तते। अत्र मुख्याः विषयाः भवन्ति। नपदान्तद्युर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चर्विधिषु इति सूत्रे विधिशब्दे भावसाधनत्वम् इति सिद्धान्तः, तथा पदान्तशब्दे सप्तमी तत्पुरुषसमासः इति अयं विषयः। महिष्मान् इत्यत्र जश्त्वं कथं नास्ति इत्ययं विषयः। एवं पूर्वत्रासिद्धेन स्थानिवत् इति वार्तिकम् अवष्टभ्य दुर्वचनादिग्रहणस्य प्रत्याख्यानम् इत्यादयः विषयाः अस्मिन् पाठे भविष्यन्ति। गतेषु त्रिषु पाठेषु स्थानिपदादेशः अनल्विधौ अचः परस्मिन् पूर्वविधौ इत्येते विषयाः पठिताः। नपदान्तसूत्रे पदान्तविधौ स्थानिवत् नास्ति इति एकैकस्य पदान्तविधौ, दुर्वचनविधौ, वरेविधौ इत्यादिषु सर्वेषु किं किम् उदाहरणमिति तत्र दृष्टम्। इदानीं शेखरे तत्र विधिशब्दः किं साधनः इति प्रतिपाद्यते। तथा हि तत्र वाक्यम् अत्र विधिशब्दो भावसाधनः इति। इत्युक्ते विपूर्वात् धान्यः किप्रत्यये कृते उपसर्गे घोक्किः इति सूत्रेण किप्रत्यये कृते विधिशब्दः सिद्ध्यति। अचः परस्मिन् पूर्वविधाव् इत्यत्र विधिशब्दस्य कर्मसाधनत्वं भावसाधनत्वं च तन्त्रेण आश्रितम्। अत्रापि तथैव वा इति संशयः स्यात्। किप्रत्ययोऽयं किं कर्मणि भवति वा उत भावे वा इति। यदि कर्मणि किः तर्हि विधिशब्दस्य विधेयं कार्यम् इत्यर्थः। पदान्तद्दुर्वचनवरेयलोपस्वरसवर्ण अनुस्वार दीर्घजशि चर् इत्येतैः सह विधिशब्दस्य प्रत्येकं सम्बन्धात् पदान्तस्य कार्ये, द्विवचनरूपे कार्ये, वरे परे कार्ये इत्येवं क्वचित् समानाधिकरण्येन क्वचित् वैयधिकरण्येन च अन्वयः वक्तव्यः स्यात्। यदि भावे किप्रत्ययः तर्हि विधिशब्दस्य विधानम् इत्यर्थः। तदा पदान्तस्य विधाने, दुर्वचनस्य विधाने, वरे विधाने, यलोपस्य विधाने इत्येवं कर्मषष्ठ्यन्ततयैव सर्वत्र अन्वयः भवितुमर्हति। वरे इत्येकत्रैव तु अन्यथा भवति। तत्र तु वरे लुप्तं न स्थानिवदिति तत्र विशेषो वर्तते। विधिशब्दस्य कर्मसाधनत्वे पदान्तस्य विधिः इति सम्बन्धसामान्यषष्ठ्यन्तस्य समासः। पदान्तस्य कार्यं पदान्तोद्देश्यकं कार्यम् इत्यर्थः। पदान्तस्य कार्ये कर्तव्ये परनिमित्तकः अच आदेशो न स्थानिवत् स्यात् इत्यर्थः भवति। तदानीम् अस्मिन् पक्षे वेतस्वानित्यादौ दोषो यद्यपि न भविष्यति, तथा हि वेतस् मत् इति जाते कुमुद नड वेतसेभ्यो डमतुप् इति सूत्रेण वेतसशब्दात् डमतुप् प्रत्ययः। तत्र डित्वात् टिलोपे वेतस् मत् इति जाते परनिमित्तकः टिलोपः स्थानिवत् भवत्येव सकारस्य ऋत्वे कर्तव्ये। तदर्थं पदसंज्ञायां वा कर्तव्यायां नाम सकारस्य ऋत्वे कर्तव्ये वा ससजुषोरुः इति सूत्रप्रवृत्त्यर्थं पदसंज्ञायां कर्तव्यायां वा तत्र स्थानिवत् भवति। तदानीं यदा स्थानिवत् भवति तदानीं सकारस्य पदान्तत्वाभावात् दोषो न भविष्यति। यदि सकारः पदान्तः अभविष्यत् तर्हि स्थानिवत् न भविष्यत्। तथा च स्थानिवद्भावसत्वात् सकारान्तस्य पदत्वं भवति, तद्वार्गऋत्वं च न भविष्यति।
स्थानिवद्भावसत्वात् सकारान्तस्य पदत्वं तद्वारकत्वं च न भविष्यति। परन्तु अस्मिन् पक्षे षडिक इत्यत्र जष्टुं न सिद्ध्येत् इति दोषः। तथा हि षडङ्गुलिशब्दात् बहुवचो मनुष्यनाम्नः ठज् वा इति सूत्रेण ठजि, ठाजादावूर्ध्वं द्वितीयादचः इति सूत्रेण ङ्गुलि इत्यंशस्य लोपे ठस्येकः इति ईकादेशे षड ईक इति जायते। इकप्रत्ययनिमित्तकं भत्वम् इदानीं षड इत्यकारान्तस्य भवति। ततश्च यस्येति च इत्यकारलोपे षड् ईक, षड इत्यकारान्तनिष्ठा भसंज्ञा स्थानिवद्भावेन षड् इत्यस्मिन् डकारान्ते अधिदिश्यते। न च अकारलोपस्य अचः परस्मिन् पूर्वविधौ इति स्थानिवद्भावात् अकारान्तस्यैव भसंज्ञा भविष्यति। अकारेण व्यवधानात् इकारान्ते भसंज्ञा न लभ्या इति वक्तुं शक्यते। इकारान्तस्य अन्तर्वर्तिविभक्त्या पदत्वात्, डकारान्तस्य पदान्तत्वात्, डकारान्ते भसंज्ञायाश्च पदसंज्ञानिवृत्तिसम्पादनद्वारा पदान्तडकारस्य षकारत्वप्रत्यापत्यर्थत्वात्, एवं परम्परया भसंज्ञायाः अपि पदान्तोद्देश्यकविधित्वात् न पदान्तेति स्थानिवद्भावनिषेधात्। तथा च षडित्यस्य भत्वे सति एकसंज्ञाधिकार अनुरोधेन पदसंज्ञायाः निवृत्तौ तन्निमित्तक ज्येष्ठस्यापि निवृत्तिः स्यात्। षशिकः इति लभ्यते इत्यापद्यते, षडिक इति च इष्यते। तदुक्तं भाष्ये यदि कर्मसाधनः षडिको न सिद्ध्यति इति। भावार्थे किप्रत्ययः इति स्वीकारे तु विधानम् इत्यर्थः। पदान्तस्येति कर्मणि षष्ठ्यन्तस्य समासः। पदान्तकर्मकं विधानम् इत्यर्थः। पूर्वस्मिन् पक्षे उद्देश्यस्य पदान्तत्वे सति निषेधप्रवृत्तिः, अस्मिन् पक्षे विधेयस्य पदान्तत्वेन चिकीर्षितत्वे निषेधप्रवृत्तिः इति भेदः। वेतस्वानित्यादौ उद्देश्यस्य सकारस्य पदान्तत्व अभावेपि विधेयस्य ऋत्वस्य पदान्तत्वेन चिकीर्षितत्वात् निषेधप्रवृत्तौ स्थानिवद्भाव अभावात् सकारान्तस्य पदत्वं तद्वारा ऋत्वं च प्राप्नोति इति दोषः। षडिक इत्यत्र तु न दोषः। तथा हि षड् इक इति जाते इकारः पदान्त एव अस्ति, डकारः पदान्त एव अस्ति। तस्मात् न केनापि सूत्रेण डकारो वा तत्स्थाने कार्यान्तरं वा न कर्तव्यमस्ति। भत्वं सम्पाद्य पदत्वनिवर्तनद्वारा षकारप्रत्यापादनं तु न पदान्तत्वेन विधानं किन्तु भान्तत्वेन विधानम्। अतः न पदान्तसूत्रं न प्रवर्तिष्यते। अत्र शेखरवाक्यं प्रवर्तते। पदान्तेत्यत्र अन्तशब्दः चरमावयववाची कर्मषष्ठ्या समासः, तेन एषो यन् हसति इत्यादौ एतत्तदोः इति सुलोभो न। इणः शतरि यन् इति रूपं, तत्र यणः स्थानिवत्वात्, उत्वे च न स्थानिवत् अनेन निषेधात्। स्पष्टं चेदं भाष्ये इति भाष्यप्रतिरूपोद्योते निरूपितम् इति। अस्य विशदीकरणं भवति। सूत्रस्थे पदान्तशब्दे अन्तशब्दः चरमावयववाची, पदान्तस्य इति कर्मषष्ठ्यन्तस्य विधिशब्देन समासः। तथा च पदचरमावयवकर्मकं विधानम् इत्यर्थः। तथा च पदमुद्दिश्य यदा चरमावयवत्वेन किञ्चिद् विधेयं तदा परनिमित्तकः अच आदेशो न स्थानिवत् इत्यर्थः सूत्रप्रथमांशस्य। यथा वाक्यसंस्कारे एतद् एषो यन् इत्यत्र एतद् सु ईण् शतृ इत्यत्र प्रक्रिया भवति। त्यदाद्यत्वे तकारस्य सत्वे षत्वे च एष स्, ईण् शतृ इत्यत्र च इ अत् इत्यवस्थायाम् इणो यण् इति यणादेशे यत् इति भवति। विभक्तिकार्ये कृते यन् इति। एषा स् यन् इत्यत्र शतृप्रत्ययनिमित्तकस्य यकारादेशस्य स्थानिवद्भावात् एतत्तदोः सुलोभोकोरनन्यसमासे हलि इत्यनेन विहितः सुलोभो न भवति हल्परकत्व अभावात्। एषा स् यन्
एष ऋ यन् हसिच इति उत्वे कृते एषो यन् गुणे च एषो यन् इति भवति। अत्र पदमुद्दिश्य चरमावयवत्वेन न किञ्चित् विधीयते इति कृत्वा न पदान्तेति निषेधो नास्ति। हसिच इति उत्वं तु प्रवर्तिष्यत एव। उत्वे कर्तव्ये तु स्थानिवद्भावनिषेधात्। तथा हि रेफस्य उकारः क्रियमाणः पदस्य चरमावयवो भविष्यति। एष उ यन् उकारस्य पदचरमावयवत्वात् न पदान्तेति निषेधो नात्र भविष्यति। एवञ्च एषो यन् इति रूपं भवति। अनन्तरं शेखरवाक्यं भवति अत्र पदे अन्तः इति सप्तमीसमासो भाष्ये उक्तः। तेन प्रत्यासत्या पदे परतः चरमावयवे कार्ये कर्तव्ये परपदस्थाजादेशस्यैव अनेन स्थानिवत्वनिषेधः इति वेतस्वानित्यादो न दोषः इति। सूत्रे पदस्य अन्तः पदान्तः इति षष्ठीसमासो न, किन्तु पदे अन्तः पदान्तः इति सप्तमीसमासः। तथा च पदे परे अचः आदेशः स्थानिवत् न स्यात्, पूर्वस्य चरमावयवे कर्तव्ये इत्यर्थः सम्पद्यते। प्रत्यासत्या अच आदेशः इत्युक्ते तत्र अच् परपदस्थः बोध्यः। एवं सप्तमीसमास आश्रयणे फलं वेतस्वानित्यादौ सकारस्य ऋत्वाभावः। तथा हि कुमुदनडवेतसेभ्यो डमतुप् इति सूत्रेण वेतसशब्दात् डमतुपि, टेः इति सूत्रेण टिलोपे, वेतस् मत् इत्यवस्थायां ससजुषोरुः इत्यनेन सकारस्य ऋत्वं प्राप्नोति। यदि पदान्तशब्दे षष्ठीसमासः आश्रीयेत तर्हि ऋत्वस्य पदचरमावयवत्वात् तस्मिन् कर्तव्ये टिलोपस्य यत् स्थानिवत्वम् अचपरस्मिन् इत्यनेन लभ्यते तत् प्रतिषेधः प्राप्नोति। तथा च ऋत्वं स्यात्। पदे अन्तः इत्यर्थे तु पदपरगत्वाभावात् अजादेशस्य लोपस्य परपदस्थत्वाभावात् स्थानिवत्वनिषेधः न भविष्यति। ततश्च स्थानिवद्भावेन पदस्य अकारान्तत्वात् सकारान्तत्वाभावात् ऋत्वाभावः सिद्ध्यति। इदानीं शेखरे अन्यवाक्यमस्ति न चैवमपि पूर्वत्रासिद्धीये न स्थानिवत् इति निषेधोऽत्र दुर्वारः। पदे अन्तः इत्यर्थेन तत्र स्थानिवत्वनिषेधव्यावृत्तिपरभाष्यप्रामाण्येन पूर्वत्रासिद्धे इत्यत्र पदचरमावयवविधायक अतिरिक्तस्यैव त्रैपादिकस्य ग्रहणात् इत्युक्ते भाष्यविरोधमुद्भाव्य तत्र परिहारः उच्यते। प्रकृतसूत्रभाष्ये पूर्वत्रासिद्धीये न स्थानिवत् इति वार्थिकं पठितं याष्टिः पाक्तिः इत्यादि सिद्ध्यर्थं। तथा च पदान्तः इत्यंशेन कृतस्य स्थानिवत्वनिषेधस्य अभावेपि पूर्वत्रासिद्धीये न स्थानिवत् इति वार्तिकेन निषेधः प्राप्नोत्येव। तथा हि वेतस डमतुप् वेतस् मत् इति स्थिते पूर्वत्रासिद्धीये न स्थानिवत् इति वार्तिकेन स्थानिवद्भावनिषेधात् ऋत्वे कर्तव्ये टिलोपस्य स्थानिवत्वाभावात् ससजुषोरुः इति त्रैपादिकेन सूत्रेण सकारस्य ऋत्वं प्राप्नोति इत्येवम् आक्षेपः कृतः। तस्य समाधानं भवति वेतस् मत् इत्यत्र ऋत्ववारणाय स्थानिवद्भावनिषेध अभावार्थं भाष्यकृता पदे अन्तः पदान्तः इति सप्तमीसमास आश्रयणं कृतम्। अत एव सप्तमीसमास आश्रयणादेव यस्मिन् त्रैपादिके विधौ पदचरमावयवः विधीयते तत्र स्थानिवद्भावनिषेधो नास्ति, किन्तु तदतिरिक्तेष्वेव त्रैपादिकेषु तेन वचनेन स्थानिवद्भावनिषेधः इति स्वीकर्तव्यं भाष्यकारप्रामाण्यात्। अनन्तरं शेखरवाक्यमस्ति अत एव महिष्मानित्यत्र जस्त्वं न इति। वेतसाड्मतुप् टेः इति सूत्रेण टिलोपे वेतस् मत् इति जाते ससजुषोरुः इति त्रैपादिकेन सूत्रेण ऋत्वं प्राप्नोति, किन्तु पूर्वत्रासिद्धीयेन स्थानिवत् इति वार्तिकेन स्थानिवद्भावनिषेधात् कथं ऋत्वे कर्तव्ये टिलोपस्य स्थानिवत्वम् इति प्रश्नो भवति। तत्र उच्यते वेतस् मत् इत्यत्र ऋत्ववारणाय भाष्यकृता पदे अन्तः पदान्तः इति सप्तमीसमासमाश्रित्य स्थानिवद्भावनिषेधनिवारणात् यस्मिन् त्रैपादिके विधौ पदचरमावयवः विधीयते तत्र स्थानिवद्भावनिषेधो नास्ति, किन्तु
तदतिरिक्तेषु एव त्रैपादिकेषु तेन वचनेन स्थानिवद्भावनिषेधः इति ज्ञायते भाष्यकारप्रामाण्यात्। अत एव महिषाच्चेति वक्तव्यमिति वार्तिके महिषशब्दात् डमतुपि टिलोपे तस्य स्थानिवत्वमाश्रित्यैव षकारस्य झलाञ्जषोन्ते इत्यनेन त्रैपादिकेन प्राप्तं ज्येष्ठं वार्यते। झलाञ्जषोन्ते इत्यनेन पदचरमावयवः विधीयते। शेखरे वाक्यं सूत्रे जष्पदेन झलाञ्जष्झषि इत्यस्यैव ग्रहणं चर् सन्निहितस्यैव ग्रहण औचित्यात् कार्यकालपक्षेऽपि त्रिपाद्याम् अन्तरङ्गपरिभाषा न प्रवर्तते इति वक्ष्यते इति न तया अस्य सिद्धिः इति। अत्र संशयः महिष मत् इत्यवस्थायां पूर्वत्रासिद्धीयेन स्थानिवत् इति वचनस्य पदचरमावयवविधायक अतिरिक्तविषयकत्वेन अप्राप्तावपि अस्मिन्नेव सूत्रे न पदान्तसूत्रे जश् विधौ स्थानिवत् न इत्यंशेन स्थानिवत्वनिषेधः प्राप्नोत्येव खलु इति। तत्र उत्तरं झलाञ्जषोन्ते इति अष्टमाध्याये द्वितीयपादे विद्यते। झलाञ्जष्झषि इति चतुर्थपादे अभ्यासे चर्चा खरिचा इति चर्विधायकसूत्रसमीपे विद्यते। तथा च जषि चर् विधिषु इति सूत्रे इत्यत्र चर् सन्निहितस्यैव जष्टुस्यैव चर् सन्निहितस्य जष्टुस्यैव ग्रहणमुचितं न तु विप्रकृष्टस्य जष्टुस्य। एवं स्वीकारे सति अयं दोषो न भविष्यति। अत्र पुनः संशयः महिष मत् इत्यत्र पदसंज्ञकस्य महिष इत्यस्य षकारस्य झलाञ्जषोन्ते इति जष्टुं कर्तव्यं टिलोपस्तु डमतुपि परे महिष इत्यस्य कर्तव्यः। तथा च महिष डमतुप् इति टिलोपस्य अङ्गं निमित्तनिमित्तसमुदायः महिष इत्येतावान् अंशः जष्टुस्य अङ्गं तच्च टिलोपशास्त्रीयनिमित्तनिमित्तसमुदाय अन्तर्गतः इति अन्तरङ्गं जष्टुं टिलोपः बहिरङ्गः। अतः असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषयैव अत्र जष्टुं वारयितुं शक्यते खलु इति। अत्र समाधानं बहिरङ्गपरिभाषा सप्तमाध्याये वाह ऊठ् इत्यत्र ज्ञापिता। ततश्च बहिरङ्गपरिभाषा दृष्ट्या त्रैपादिकशास्त्राणाम् असिद्धत्वात् यथोद्देशं संज्ञापरिभाषमिति पक्षे बहिरङ्गपरिभाषायाः त्रैपादिकसम्बन्धिनी व्यवस्था बहिरङ्गपरिभाषया त्रैपादिकसम्बन्धिनी व्यवस्था न शक्यते कर्तुं। कार्यकालं संज्ञापरिभाषमिति पक्षेऽपि बहिरङ्गपरिभाषया व्यवस्था न भविष्यति। कुतः यत्र बहिरङ्गशास्त्रं सिद्धकाण्डे विद्यते अन्तरङ्गशास्त्रं तु असिद्धकाण्डे विद्यते तत्र पूर्वत्रासिद्धमित्यनेन कण्ठतः उक्तेन सूत्रेण असिद्धकाण्ठस्थस्य असिद्धत्वमुच्यते। आनुमानिक्या बहिरङ्गपरिभाषया तु सिद्धकाण्डस्थस्य असिद्धत्वमुच्यते। तयोः विरोधे आनुमानिकीं परिभाषां सूत्रमेव बाधते इति उक्तम्। एवञ्च सर्वथा त्रिपाद्यां बहिरङ्गपरिभाषायाः प्रवृत्तिः नास्ति इति सिद्धान्तः अन्यत्र कृतः। किञ्च जष्टुस्य टिलोपस्य च निमित्तनिमित्तसमुदायः समानः। तस्मात् अत्र तथा हि पदसंज्ञाद्वारा जष्टुं प्रत्यपि डमतुप् निमित्तमेव न केवलं महिष इत्येतत् निमित्तम्। अतः टिलोपजष्ट्वयोः अन्यतरस्य अन्तरङ्गत्वम् अन्यतरस्य बहिरङ्गत्वम् इत्येवं वक्तुं न शक्यते निमित्तनिमित्तसमुदायस्य उभयोः विषये तु समानत्वात्। अनन्तरं शेखरे वाक्यमस्ति गोचा इत्यादौ गतिकारकोपपदानाम् इत्यस्य अनित्यत्वेन सुबुत्पत्त्यनन्तरमेव समासः इति। ननु यदि पदे अन्तः पदान्तः इति सप्तमीसमासः आश्रीयते तर्हि गोचा इत्यादौ अवङादेशः प्राप्नोति। तथा हि गामञ्चतीत्यर्थे गोशब्दे उपपदे ऋत्विग्दधृक् स्रग् दिग् उष्णिग् अञ्चु युजि कृञ्चाञ्च इति सूत्रेण अञ्चुधातोः क्विन् प्रत्ययः गो ङस् अञ्च् क्विन् इत्यवस्थायाम् उपपदमतिङ् इति सूत्रेण समासः। गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति वचनात्
सुबुत्पत्तेः पूर्वमेव समासः अनिदितां हल उपधायाः क्ङिति इति सूत्रेण न लोपे सुपोधातुप्रातिपदिकयोः इति नसोलुकि गो अच् क्विन् क्विनः सर्वस्य लोपः ततः तृतीयैकवचने गो अच् टा अचः इति सूत्रेण अल्लोपे गो च आ इति जाते तत्र गोचा इति रूपं इष्यते परन्तु अल्लोपस्य स्थानिवद्भावेन अवङादेशः प्राप्नोति सर्वत्र विभाषा गोः इति सुबुत्पत्तेः प्राक् समासात् अच् इत्यस्य पदत्वाभावात् पदे अन्तः इति सप्तमी समासे स्वीक्रियमाणे अवङादेशस्य पदान्तविधित्वाभावात् स्थानिवद्भावनिषेधः न सिद्ध्येत् इति अत्र आक्षेपः अत्र समाधानम् उक्तं गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति वचनम् अनित्यम् अत एव साहितस्य धनक्रीता इत्यादयः प्रयोगाः सिद्ध्यन्ति प्रकृते सुबुत्पत्त्यनन्तरमेव समासः गो ङस् अञ्च् क्विन् सु इति तत्र सुब्लुकि नलोपे क्विनः लोपे गो अच् ततः तृतीयायाम् अल्लोपे च गो च आ इति जाते च इत्यस्य अन्तर्वर्ति विभक्तिमाश्रित्य प्रत्ययलक्षणेन सुबन्तत्वात् पदत्वे सति तस्मिन् परे अवङादेशस्य सप्तमी समासपक्षे पदान्तविधित्वात् स्थानिवद्भावनिषेधः सिद्ध्यति तथा च दोषो न भविष्यति इति तत्र अनन्तरं शेखरवाक्यम् उत्तरपदत्वे च इति प्रत्ययलक्षणप्रतिषेधश्च प्रत्यासत्य उत्तरपदस्य कार्यत्वे एवेति न दोषः इति गो च आ इति स्थिते च इत्यस्य प्रत्ययलक्षणेन कथं पदत्वमुच्यते उत्तरपदत्वे च अपदादिविधौ इति प्रत्ययलक्षणनिषेधः विद्यते उत्तरपदस्य पदत्वे कर्तव्ये प्रत्ययलक्षणं नास्ति इति तदर्थः तथा च पूर्वोक्तं समाधानम् अशुद्धम् इति चेत् तथा न प्रत्ययलक्षणेन उत्तरपदस्य पदत्वे प्राप्ते तन्निषेधो हि प्रत्यासत्य उत्तरपदस्यैव पदत्वप्रयुक्त कुत्वादिकार्य अभावाय कृतः न तु अन्योद्देश्यककार्यं प्रति निमित्तत्वे प्राप्ते तदभावाय प्रकृते च इत्यतः पूर्वस्य गो इत्यस्य अन्तावयवत्वेन आवङि प्राप्ते तस्य च इत्यस्य उत्तरपदस्य पदत्वम् आश्रीयते न तु च इत्यस्यैव किञ्चित् कार्यं भवतु इति धिया अतः प्रत्ययलक्षणं निर्बाधमेव तथा च पूर्वोक्तं समाधानं युक्तमेव इति इदानीं तत्र शेखरवाक्यम् अस्ति पदे इति पदत्वयोग्योपलक्षणं वा अत्र इदं भाष्यमपि मानम् इति अथवा इत्युक्ते गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति परिभाषायाः अनित्यत्वमाश्रित्य पूर्वं समाधानमुक्तम् अत्र तु तस्य सुबुत्पत्तेः पूर्वं समासेपि तस्य अनित्यत्व अनाश्रयणेपि नास्ति दोषः इति प्रतिपाद्यते पदे अन्तः इत्यत्र पदशब्दः न मुख्यं पदसंज्ञकम् आचष्टे किन्तु पदत्वयोग्यम् इत्यर्थकः सः पदे इत्यत्र पदत्वयोग्ये नाम प्रातिपदिके इति व्याख्यानम् आश्रीयते तथा च तत्र गोचा इत्यादौ च इत्यस्य पदत्व अभावेपि पदत्वयोग्यता अस्ति इति कृत्वा दोषो नास्ति इति तत्र प्रतिपाद्यते उत्तरपदत्वे च अपदादिविधाविति वार्तिकस्य पदे अन्तः इत्यत्र पदशब्दस्य वा ईदृशार्थस्वीकारे पदान्त इत्यत्र सप्तमी तत्पुरुष आश्रयणपरं भाष्यमेव प्रमाणम् अथवा गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति वचनानुसारेण गोशब्दस्य सुबुत्पत्तेः प्राक् समासेपि दोषो नास्ति इत्येवं परमिदं शेखरवाक्यम् अनन्तरं शेखरवाक्यम् अत्र पदचरमावयवादिसाधकः प्रतिबन्धकश्च स्थानिवद्भावः निषिध्यते विनिगमनाविरहादिति कः आशयः स्थानिवद्भावे सति यदि यः कश्चिद् वर्णः पदचरमावयवः आपद्यते
तर्हि तस्य वर्णस्य पदचरमावयवत्वं माभूत् इत्येतदर्थं स्थानिवद्भावप्रतिषेधः भवितुमर्हति। यथा गामञ्चति इत्यर्थे गवाच् इति प्रातिपदिकात् तृतीयैकवचने गो अच् आ इति स्थिते अचः इत्यल्लोपे तस्य स्थानिवद्भावे सति सर्वत्र विभाषा गोः इति सूत्रेण अवगादेशः क्रियते चेत् स पदचरमावयवो भविष्यति इति तथा माभूदिति कृत्वा स्थानिवद्भावः निषिध्यते। तथा च गोचा इति सिद्ध्यति। अत्र पदचरमावयवसाधकः स्थानिवद्भावः निषिध्यते। तथा वेतस्वान् इत्यत्र वेतस डमतुप् इति स्थिते टिलोपे वेतस् मत् इति जाते टिलोपस्य स्थानिवद्भावे सति सकारान्तस्य पदसंज्ञा भवेत्। तद्वारा पदान्तस्य सकारस्य ऋत्वं भवेत्। ऋश्च कृतः पदचरमावयवो भविष्यति। तथा च पदचरमावयवत्वेन ऋत्वस्य साधकः तदर्थमपेक्षितायाः पदसंज्ञायाः साधकः टिलोपस्य स्थानिवद्भावः निषिध्यते। अत्र परम्परया पदचरमावयवसाधकत्वं स्थानिवद्भावस्य। येषो यन् हसति इत्यत्र एष सु इण् शतृ इति स्थिते ऋत्वे कृते इणो यण् इति यणादेशस्य कृते एष ऋ यन् इति जाते यणादेशस्य स्थानिवद्भावे सति हसिजा इत्युत्वं न सिद्ध्येत्। ऋत्वस्य उत्वं क्रियमाणं पदचरमावयवो भविष्यति इति तत्प्रतिबन्धकः स्थानिवद्भावः प्रकृते न पदान्ते इत्यनेन निषिध्यते। पदचरमावयवप्रतिबन्धकस्य स्थानिवद्भावस्य निषेधे च कृते पदचरमावयवः सिद्ध्यति। तथा च स्थानिवद्भाव अभावे हश्परकत्वात् उत्वे एषो यन् इति सिद्ध्यति। दधि ऋचति इत्यर्थे कर्मण्यण् इति सूत्रेण दधिशब्दे उपपदे ऋच धातोः अणि दधि ऋच अण् इति जाते पुगन्तलघूपथस्य च इति ऋकारस्य गुणे रबरत्वे दधि अर्च अण्। अत्र परनिमित्तकस्य गुणादेशस्य स्थानिवद्भावे सति ऋत्यकः इति प्रकृतिभावः प्राप्नोति। ततश्च इकोयणचि इति यणादेशस्य पदचरमावयवत्वं न सिद्ध्येत्। पदचरमावयव यणादेशप्रतिबन्धकस्य प्रकृतिभावस्य प्रतिबन्धकः स्थानिवद्भावनिषेधः अत्र। तथा च अत्र परम्परया पदचरमावयवस्य प्रतिबन्धकः स्थानिवद्भावः इति द्रष्टुं शक्यते। पदान्तादेः साधकस्य स्थानिवद्भावस्य निषेधः इत्युक्ते तत्र पदान्तादिविधिः प्रतिबन्धव्यः इत्यर्थः। यथा कानि सन्ति इत्यादौ इकारस्य यणादेशः क्रियते चेत् स पदान्तो भविष्यति स प्रतिबन्धव्यः। तदर्थञ्च श्नसोरल्लोपः इत्यनेन विहितस्य अल्लोपस्य स्थानिवद्भावः प्रतिषिध्यते। स्थानिवद्भावे सति यणादेशो भविष्यति यः पदान्तो भवेत्। यः स्थानिलक्षणप्रतिषेधार्थं स्थानिवद्भावः प्रतिषेध्यः। एषो यन् हसति इत्यादौ रोः हसिचेति उकारादेशे कृते स पदान्तो भविष्यति सः आवश्यकः। तदर्थञ्च इणो यण् इत्यनेन विहितस्य यकारादेशस्य स्थानिवद्भावः प्रतिषिध्यते। स्थानिवद्भावे सति उकारादेशो न भविष्यति ततश्च स पदान्तो न सिद्ध्येत्। इह आदेशलक्षणभावार्थं स्थानिवद्भावः प्रतिषेध्यः। अनन्तरं शेखरवाक्यम् एतत् सूत्रभाष्य कमेर्णिङ् इत्यादि सूत्रभाष्यैः पूर्वत्रासिद्धेन स्थानिवत् इत्यवष्टभ्य वरेयलोपस्वर दीर्घग्रहणवर्ज्यं दुर्वचनादि प्रत्याख्यातम् इति लभ्यते इति। नपदान्तसूत्रे भाष्ये क्वि लुग् उपधात्व चङ्परनिर्ह्रास कुत्वेषु उपसङ्ख्यानं पूर्वत्रासिद्धे च दुर्वचनादीनि च वरेयलोपस्वर वर्जम् इति वार्तिकानि पठितानि। निजन्तात् पचधातोः क्तिनि नेरनिटीति निलोपे पाच् ति इति जाते परनिमित्तकस्य निलोपस्य स्थानिवद्भावात् ततः पूर्वस्य चकारस्य चोःकुः इति कुत्वं न सिद्ध्येत्। पाक्तिः इति तु इष्यते। तथा यङन्तात् पचधातोः पापक्तिः इति रूपम् इष्यते। पापच यङ् ति इति स्थिते अतो लोपः इति यङ् अकारस्य लोपोव्योर्वलीति यकारलोपे च यङ् अकारस्य लोपे
ലോപോവ്യോർവലി ഇതി യകാരാലോപേ ച കൃത്തെ ചകാരസ്യ ചോക്കുഃ ഇതി കുത്വം ആവശ്യകം. അല്ലോപസ്യ സ്ഥാനിവദ്ഭാവേ സതി തന്ന സിദ്ധ്യേത്. ഏവം യാഷ്ടിഃ യായഷ്ടിഃ സ്കന്ദയതീതി സ്കൻ കാഷ്ടം തക്ഷയതീതി കാഷ്ടതക് ഇത്യാദീനി ബഹൂനി രൂപാണി അചപരസ്മിന്നിതി സ്ഥാനിവദ്ഭാവേ സതി ന സിദ്ധ്യന്തി തേഷാം സിദ്ധ്യർത്ഥം പൂർവത്രാസിദ്ധേന സ്ഥാനിവത് ഇതി വ്യാപകം നിഷേധവാക്യം പ്രണേയം ഇതി വാർത്തികാർത്ഥഃ. ന പദാന്ത പൂർവത്രാസിദ്ധീയ വരേയലോപസ്വരവിധിഷു ഇതി സൂത്രം കർത്തവ്യം. തഥാ ച ദുർവചന സവർണ അനുസ്വാര ദീർഘഗ്രഹണം ന കർത്തവ്യം ഭവതി ഇതി ലാഘവം. തേഷാം വിധീനാം പൂർവത്രാസിദ്ധീയത്വാദേവ സിദ്ധേഃ. കമേർണിങ് ഇത്യത്ര തു ഭാഷ്യെ ഏതദിദാനീം ദീർഘഗ്രഹണസ്യ പ്രയോജനം ദീർഘവിധിം പ്രതി അജാദേശോ ന സ്ഥാനിവത് ഇതി ചിണ്ണമുലോർദീർഘോന്യതരസ്യാമിതി ദീർഘഗ്രഹണസ്യ ന പദാന്തസൂത്രേണ സ്ഥാനിവദ്ഭാവ നിഷേധസിദ്ധിപ്രയോജനം ഇതി പ്രതിപാദിതം. തഥാ ച ന പദാന്തസൂത്രേ ദീർഘവിധിഗ്രഹണേന ന കേവലം ത്രൈപാദികവിധേ ദീർഘവിധേഃ ഗ്രഹണം അതഃ പൂർവത്രാസിദ്ധേന സ്ഥാനിവത് ഇതി വചനേന ന പദാന്തസൂത്രസ്ഥ ദീർഘഗ്രഹണസ്യ അഗതാർത്ഥത്വാത് വരേ യലോപസ്വര ദീർഘഗ്രഹണവർജം ഇതി സ്വീകരണീയം ഇതി നാഗേശമതം. ചിണ്ണമുലോർ ദീർഘോ അന്യതരസ്യാം ഇത്യത്ര ചിണ്ണമുലോः അന്യതരസ്യാം ഇത്യേവം മിതാം ഹ്രസ്വः പൂർവസൂത്രോക്തः ഹ്രസ്വ एव വികല്പ്യതാം ദീർഘവിധിः കിമർത്ഥः इति പ്രശ്നെ ഹ്രസ്വേ വികല്പ്യമാനെ സഹ ണ്യന്താത് ണൗ നിലോപസ്യ സ്ഥാനിവദ്ഭാവാത് ന സിദ്ധ്യതി ഇതി സമാധാനം. ദീർഘവികല്പേ തു ന പദാന്തസൂത്രേണ സ്ഥാനിവത്വ നിഷേധः